भगवत्याः द्विप्रकारः भवति। मातश्री त्रिपुरी दुर्वासा मुनिः लिखति त्रिपुरा महिम्नस्तोत्रे, मातश्री त्रिपुरी परात् परतरी देवी त्रिलोकी महासौन्दर्यार्णवमन्थनोद्भवसुधा प्राचुर्यवर्णोज्ज्वला उद्यद्भानुसहस्र नूतन जपा पुष्प प्रभम ते वपुः स्वान्ते में सुरतु त्रिकोणनिलयं ज्योतिर्मयं वाङ्मय। तो ज्योतिर्मयं रूपं भवति बिन्दुस्वरूपः। नमस्ते समस्तेषु बिन्दुस्वरूपे ईश्वरात्मिका भगवत्याः बिन्दुस्वरूपाय नमः। नमस्ते रवत्वेन तत्त्वाभिधाने। द्वितीयं रूपं भवति नादात्मकः, ज्योतिर्मयं वाङ्मयं। वाङ्मयं रूपं भवति तत्त्वात्मकम्, अर्थात् अत्र तत्त्वम् इत्यनेन अकजटादिवर्णानाम् और स्वराणां च ग्रहणं भवति। यतोहि तत्त्वात्मकं तत्र तत्त्वानाम् और तेषां वर्णाक्षराणां ग्रहणं तेषां निरपेक्षरवत्वेन। अत्र निरपेक्षरवः यथा श्रुतिर्भवति, आगमिकानां मते निरपेक्षरवः अहमर्थः भवति। आदिक्षान्तमहर्निशं नदति या शब्दराशि परा पश्यन्ति त्युतमध्यमा खलु परा तस्या परा वैखरी। ये अकारादिक्षकारांत अक्षमाला सदैव, ये सर्वोऽपि जनाः वर्णात्मकं भगवत्याः रूपं सर्वेषां हृदये अन्तःकरणे नदति। तदैव रव इति पदेन उच्यते। रवत्वेन अत्र परत्वेन इति परत्वेन तत्त्वाभिधाने स्थूला ये अस्य अर्थान्तरोः पश्चात् अवलोकयिष्यामः। नमस्ते रवत्वेन तत्त्वाभिधानः, ये निरपेक्षः रवः श्रुतिरूपः रवः यः वर्तते सर्वप्राणिनाम् अन्तःकरणे रवति, स च भगवत्याः तत्त्वात्मकं रूपं, बिन्दुरूपं, नादात्मकं रूपम्। अर्थान्तर पाठान्तरे परत्वेन तत्रोक्तं मूर्तिस्ते जननी धाम घटिता स्थूलाति सूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राप्तुं न तामाश्रये। स्थूलाति सूक्ष्मा परा, स्थूला पुरा प्रोक्तं स्तुन्वन्तीषि त्वाममी स्थूलरूपं वैखरीरूपां भगवत्या करपादादि विग्रहात्मकं यद्वा भगवत्याः स्थूलं मूर्तं रूपम् एव त्रिदेवाः स्तोतुं समर्थाः भवन्ति। पररूपे तेषां गतिर्नास्ति। किन्तु अत्र केवलम् अतएव स्तोतुम् सामर्थ्याभावात् मया केवलं नमस्कारमात्रं नमांसि एव अत्र क्रियन्ते। नमस्ते परत्वेन तत्त्वाभिधाने स्थूलं रूपं त्रिदेवानां यत् वन्द्यः और परत्वेन परम रूपं भवति तत्त्वात्मकं तत्त्वात्मकं रूपं भवति परतत्त्वम्, अर्थात सूक्ष्मं रूपं। और नमस्ते महत्त्वं प्रपन्ने प्रधाने, तो एवं भगवत्याः महद अहंकार और अव्यक्त अव्यक्त रूप तत्र अव्यक्त एव नादात्मकः। अव्यक्त ये यस्माभिः स्तूयते स्तुमस्त्वां वाचम् अव्यक्ताम् हिमकुंदेन्दुरुचिषां कदम्बमालां विभ्राणाम् आपादत्तललम्बिनीम्। अव्यक्त रूपम ये बिंदु स्वरूपे रवत्वेन तत्त्वाभिधाने इत्यादिभिः भगवत्याः अव्यक्त रूपम् अत्र प्रतिपादितम्। तदनन्तरं भवति महत्तत्त्वम्। ब्रह्मणो अव्यक्तं सच्चिदानंद विभवात् सकलात् परमेश्वरात् आसीत् शक्तिः ततो नादः नादः बिंदु समुद्भवः नादाद बिंदु समुद्भवः। तो बिंदुआत्मकं रूपं, नादात्मकं रूपं, ततः महत्तत्वात्मकं रूपं। नमस्ते महत्त्वं प्रपन्ने प्रधाने नमस्ते त्वहंकार तत्त्वस्वरूपे। त्रिविध अहंकारः, सात्विकं राजसं वैकृतिकम् अहंकारः यद्भवति तच्च भगवत्या एव रूपम्। कथम यथा भवन्ति महदहमादयो अन्नमसृजन् यदनुग्रहतः कथम यथा भवन्ति भुवि दत्तपदानेन। तत्र यथा भुवि लोष्ट पाषाण लोष्ट काष्ठ इत्यादो न्यस्तं पदम् आपाततः पृथिव्यामेव न्यस्तं भवति, एवं भगवत्या अहंकार महत् अव्यक्तादि रूपेण स्तुता
अपि आपाततः भगवती भुवनेश्वरी अम्बा एव भवति इत्येव अत्र निगूढो प्रायः वर्तते। शोभनम् जी अग्रे जी स्वामी। अग्रे पठ्यताम्। नमः शब्दरूपे नमो व्योमरूपे नमः शब्द रूपे नमो व्योम रूपे। नमः स्पर्शरूपे नमो वायुरूपे नमः स्पर्श रूपे नमो वायु रूपे। नमो रूपतेजो रसाम्भस्वरूपे नमो रूप तेजो रसाम्बा स्वरूपे। नमस्ते स्तुगन्धात्मिके भूस्वरूपे। नमस्ते स्तुगंधात्मिके भूस्वरूपे। अत्र या स्तुतिः वर्तते सा स्तुतिः मते शङ्करभगवत्पूज्यपादानां मते यादृशी षष्टिप्रक्रिया वर्तते ताम् अनुसृत्य वर्तते। पञ्चीकरणे भगवान् भाष्यकारः लिखति यत् अविद्याशबलं ब्रह्म ब्रह्मणो व्यक्तम् अव्यक्तात् महतो अहङ्कारः अहङ्कारात् पञ्चतन्मात्राणि। अविद्याशबलं ब्रह्म द्विप्रकार बिन्दुरूपः नादरूपश्च ततो महत्तत्वं ततो अव्यक्तम् अव्यक्तात् महतो अहङ्कारः अहङ्कारात् पञ्चतन्मात्रा। तो एवं उत्तरोत्तर प्रसरक्रमेण भगवती अत्र स्तूयते। नादात्मिकां स्तुत्वा रवात्मिकां स्तुत्वा महत्तत्वात्मिकां स्तुत्वा तदनन्तरम् अहङ्कारात्मिकां स्तुत्वा अहङ्कारात् यानि पञ्चतन्मात्राणि जायन्ते तेषामपि पञ्चतन्मात्राणाम् अपि भगवत्या एव स्वरूपम् इति कृत्वा इति मत्वा एतेषामपि स्तुतिर्भवति। नमः शब्दरूपे नमो व्योमरूपे नमः स्पर्शरूपे नमो वायुरूपे इति यावत्तु स्पष्टं सरलोऽयमर्थः कथम्। जी जी स्वामी। तो एभ्यः येषां पञ्चतन्मात्राणाम् उपलब्धिस्थानानि स्थूलेन एतेषां पञ्चतन्मात्राणां स्थूल सूक्ष्म और सात्विक अहंकारेण तेजस अहंकारेण राजस अहंकारेण वैकृतिक अहंकारेण त्रिविध अहंकारेण यत् जायते तत्तत् भगवती एव प्रपञ्चावच्छिन्नात्मकत्वात् तान् व्याप्नोति इति अग्रे स्तूयते। तो शब्दस्पर्श रूप रस गंधात्मिकां स्तुत्वा श्रोत्र येषां तन्मात्राणां उपलब्धिस्थानानि इन्द्रियात्मकत्वम् इन्द्रियाणां रूपत्वेन इन्द्रियाणां रूपत्वेन भगवतीं स्तौति। नमः श्रोत्र चर्माक्षिजिह्वाक्षनासा नमो श्रोत्र चर्माक्ष जिह्वाक्षनासा। आस्य नासास्य वाक्पाणि पत्पायुसो सोपस्थरूपे यस्य वाक्पाणिपत्यायु सोपस्थ रूपे। मनोबुद्ध्यहंकार चित्तस्वरूपे मनोबुद्ध्यहंकार चित्तस्वरूपे। विरूपे नमस्ते नमो विश्वरूपे। रूपे नमस्ते विभो विश्वरूपे। तो एवं इंद्रियाणि ज्ञानेन्द्रियाणि अपि और ज्ञानेन्द्रियाणां रूपेण अपि भगवती विराजते। अर्थात इंद्रियाणां यत् तत्तद् रूपग्रहण सामर्थ्य रूपेण एव भगवत्याः संविदात्मिकायाः तत्र अनुमानं भवति। वाक्पाणिपाद कर्मेन्द्रियाणां वचनादानगमन विसर्ग आनंद हानोपादान इत्यादि रूपेण एतेषां तत्तत् व्यापाराणां तत्तत् कर्मसु सामर्थ्यम् अपि भगवत्या एव क्रियते। यत् सामर्थ्यरूपेण भगवती विराजमान तद्वत् मनसः संकल्पात्मकस्य और बुद्धि अध्यवसायात् निश्चयात्मिकाया अहंकर्तुः चिन्तनकर्तुः चित्तस्य चिन्तनात्मकस्य चित्तस्य स्वरूपेण अपि भगवती एव विश्वरूपेण विराज। पुरा यत् महत्तत्वहंकार इत्यादीनां प्रसंगः आसीत् त्रिविध अहंकारः तदासीत् समष्टि अहंकार समष्टि बुद्धि महत्तत्वं समष्टि अहंकारः ये त्रिविधो अहंकारः एवं पुनः एतेषां तु अहङ्कारतत्त्वस्वरूपे इति उक्ता इति वचनात् तत्र अहङ्कारतत्त्वम् एव अभिप्रेतम्। अत्र व्यष्टिसमस्ति प्रातिष्ठिकं प्रतिव्यक्ति यत् अहङ्काररूपेण या भगवती विराजमाना तस्याः स्तवनम् अत्र क्रियते। विरूपे तेषां स्वरूपेण
तो अत्र स्वरूपं नाम किंचित रूप तत्र नीलपीतादि वैचित्र्यं रूपं बहुत नाम तो रूपत्वमपि और विरूपत्वमपि रूपातीतमपि और रूपं विनापि भवति और रूपात्मिकापि भवति एवं विश्वरूपे विभो विभो हे भगवती नमस्ते नमसा ते नमांसि ते नमः रवित्वेन भूतान्तरात्मा दधासि रवित्वेन भूत्वान्तरात्मा ददासि प्रजाश्चन्द्रमस्त्वेन पुष्णासि भूयः जाश्चन्द्रमस्तेन पुष्णासि भूयः दहस्यग्निमूर्तिं वहन्त्याहुतिं वा दहस्यग्निमूर्तिं वहान्त्याहुतिं वा महादेवि तेजस्त्रयं त्वत्त एव महादेवि तेजस्त्रयं त्वत्त एव एवं विश्वरूपात्मिकां भगवतीं स्तुत्वा भगवत्याः तत्र अनुकृतिः इति अधिकरणं वर्तते बादरायणे यद्वा गीतासूपि वर्तते यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् यदादित्यगतं तेजं यदादित्यगतं तेजं जगदभासैतैकलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्यमामकम् इति रूप इति रविः और अग्नेः और चंद्रमसः तेज तेज तेजः तेजात्मत्वेन तेज रूपेण भगवती एव विराजमाना इत्यत्र स्तूयते अंतरात्मा दधासि तो अंतरात्मा रूपेण सूर्य आत्मा जगतस्तस्तुखश्च सूर्यः जगतः चलानाम् अचलानां सर्वेषाम् आत्मा भगवान् सूर्यः वर्तते अतएव भूत्वा अंतरात्मा दधासि अंतरात्मतया रविरूपेण प्रजाश्चन्द्रमस्त्वेन पुष्णासि भूयः चन्द्रमसः पोषकत्वेन प्रजाः पुष्णासि तत्र प्रजा चन्द्रमस्त्वेन सोमो भूत्वा रसात्मकः पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकत्वात् चन्द्रमसः पोषकत्वं वर्तते तो पोषकत्वम् औषधादिद्वारेण प्रजानां पोषकत्वेन भवति एव तत्र वर्तते दहस्यग्निमूर्तिं वहन्त्याहुतिं वा अग्निमूर्ति अग्निर्दाहकत्वशक्तिः अपि भवत्या एव भवति एव न तु भवत्या ये त्वत्त इति यत् उक्तं त्वत्त नाम त्वत्त पञ्चमी तच्च तादात्म्ये अर्थे वर्तते यतोहि अग्नेः दाहकत्वशक्तिः वह्नेः तथा पृथक् न भवति अत एव तत्त इति औपचार्यत्र पञ्चमी तत्तः पञ्चमी औपचारिकम् दहस्यग्निमूर्तिं वहन्त्याहुतिं वा वह्नेः यत् आहुत्यादिवयनम् हव्य कव्य इत्यादि वाहकत्वम् और अग्नि मूर्त्या दाहकत्वम् तत् हे महादेवी त्वत्त एव अर्थात् भवतापेव अत्र आख्यायिकाख्येन उपनिषदादौ वर्तते तन्न आदातुं तन्न शशाक दग्धुं सर्वेपि देवाः तत्र भगवती यक्षरूपेण देवानां पुरतः आविर्भूता तो देवाः अधिगन्तुं न शक्नुवन् किमेतद्यक्षमिति एकैकं कृत्वा सर्वेपि देवताः भगवत् यक्षस्य पुरतः गच्छन्ति तस्मात् किं वीर्यम् इति स यक्षः पृच्छति अहं अग्निः कथयति अहं सर्वं दग्धुं शक्नोमि वायु कथि अहं सर्वं शोषयितुं शक्नोमि अहं तद्वत् जलः सर्वम् आप्यायनं मम शक्तिः वर्तते तो स पुरतः तृणं निदधौ एकं तृणं पुरतः त्वागेनं दह्यतां तो तम् अग्निः दग्धुं न शक्नोत् सर्वेपि देवाः न शक्नोत् तेन सर्वेपि देवाः भगवती स्वरूपं सतस्मिन्नेव आकाशे आजगाम बहुशोभमानम् उमां हैमवतीम् इति भगवत्याः सुवर्णसदृशं रूपम् उमा हैमवती देवी तत्र प्रादुर्भूता सर्वेपि देवाः तां स्तुन्वन्ति तो अग्नेः दाहकत्वं रवेः प्रकाशकत्वं चन्द्रमसः पोषकत्वं और उपरि अग्निवायुवादीनामपि भङ्ग्यात् एवमेव उहा भवति तो महादेवी तेजस्त्रयं त्वत्त एव एतेषां तेजं तस्य भाषा सर्वमिदं विभाति तमेव भान्तमनुभाति सर्वं तस्य भाषा सर्वमिदं विभाति चतुर्वक्त्रयुक्ता लसद्धंसवाः
पूर्वक्त्रयुक्ता लसद्धंसवाः रजस्संश्रिता ब्रह्मसंज्ञां दधान रजः संस्कृता ब्रह्मसंज्ञां ददाना जगदसृष्टिकार्या जगन्मातृभूते जगत्सृष्टिकार्या जगन्मातृभूते परं त्वत्पदं ध्यायशीर्षि त्वमेव परं तत्पदं ध्यायशीषि त्वमेव ब्रह्माणि रूपेण ब्रह्मरूपेण भवत्याः किं स्वरूपं चतुर्वक्त्रयुक्ता हंसवाः रजोगुणं संश्रिता भवत्याः ब्रह्म इति संज्ञा भवति सृष्टिकार्ये कार्यं किं सृष्टिः तो जगतः मातृभूते परम त्वत्पदं ध्यायसीषि त्वमेव एवं यत् परम त्वत्पदं हेयीषि ध्यायसीषि त्वमेव ब्रह्मापि जगन्मातृभूते परम त्वत्पदं ध्यायसि चतुरोक्तृता लसधंसवाः रजस्संशिता ब्रह्मसंज्ञां दधाना जगश्रीकाते जगन्मातृभूते तत्परं पदं त्वमेव ध्यायसि तो अत्र स्वसंवेद्यात्मकत्वम् अपि भङ्ग्या सूचितं भवति त्वमेव तत्पदम् आत्मनः पदं ध्यायसि तत्र सद्वितीयत्वाभावात् संविदः संविधि परसंविद स्वसंविद इत्यादि भेदाभावात् विशुद्ध चिन्मात्र रूपिणी तत्र स्वयं स्वात्मानं ध्यायते यस्माकम् आगमिकेऽपि आचमनादिमन्त्रेषु एवमेव उच्यते अहमेव आत्मानं जुहोमि स्वाहा तद्वद् यहापि परं त्वत्पदं तव परमं पदं त्वं स्वयमेव ध्यायसि अस्यैव प्रत्यवमर्षः इति आगमग्रन्थेषु अस्यैव नाम विराजत् किरीटालसत्शङ्खचक्रशङ्खा विराजत् किरीटालकच्चक्रशङ्खा वहन्ति च नारायणाख्यां जगत्सु वहन्ति च नारायणाख्यां जगत्सु गुणं सत्त्वमास्थाय विश्वस्थितिं यः गुणं सप्तमास्थाय विश्वस्तिं यः करोतीह सोऽहं सोऽंशोऽपि देवि त्वमेव करोति संसोऽपि देवि त्वमेव नारायणाख्यं जगतः सत्त्वम् आस्थाय विश्वस्थित्यर्थं यद्रूपं धार्यते तद् यद्रूपं धार्यते विश्वस्थित्यर्थम् और यद्रूपं किरीट शंख चक्र इत्यादि वहन्ति या यत् चतुर्भुजा चतुरायुध शंख चक्र गदा पद्म किरीटादि युक्तं यद् भगवत्या रूपं भवति स्वयं स्वात्मानं विष्णुरूपेण भगवती बिभर्ति इति एतावता अस्य तात्पर्यम् सर्गादिहीने लसशङ्खचक्र नदतसिंहवाः अत्र नदतसिंहवाः इति अधिकं पाठः भवति अग्रे वक्ष्यति अत्र तु विराजत किरीटा लथशङ्खचक्र नारायणाख्यां च वहन्ति यः जगत्सु सत्त्वं आस्थाय विश्वस्थितिं यः करोति सः अंशः अपि त्वमेव सत्त्वांशेन जगतस्थित्यर्थं वैष्णवं रूपं धृत्वा यत् भगवान् विष्णुः नारायणः विराजते तद्वस्तुतः तवैव रूपम् जटाबद्धचन्द्रा हि गङ्गा त्रिनेत्रा जटाबद्धचन्द्रा हि गङ्गा त्रिनेत्रा जगत्संहरन्ती च कल्पावसाने जगत्संहरन्ति च कल्पावसाने अमः संश्रिता रुद्रसंज्ञां दधाना तमः संस्कृतारुद्धिसङ्गां ददाना वहन्ति परश्वक्षमाले विभासि वहन्ति परपक्षमाले विभाति जगतः संहाराय उद्यता कल्पावसाने प्रलयात्यै अतः प्रलय समये कल्पस्य अवसाने या रौद्रमूर्ति भवत्या भवति रौद्रमूर्तिः जगतीं संहर्तुं या भवति अर्थात् भवती एव रौद्ररूपेण विभाति शिवरूपेण तस्य रूपं जटा बद्ध जटायां चंद्रमा चंद्रलेखा
निवत्साः मुकङ्गा जटातः निस्सरति त्रिनेत्रा जगतः कल्पावसाने जगतीं संहरन्ति तमोगुणम् आश्रित्य या रुद्रसंज्ञा दधाना या मूर्ति भवति सापि मूर्ति भवत्या एव और भवती एव। ब्रह्मादयस्व किं हरिहरा ये किं वर्तते अपार येषां पारम् अद्यापि प्राप्तुं न शक्नुवन्ति। चण्डीचरित्रे अपि वर्तते सचिन्ता क्षमाला सुधा कुम्भलेखा सचिन्ता कमाला सुधा कुंभलेखा धरा तीक्ष्णाभेन्दुराजतकपर्दा मराठी अनार्धेन्दुराजत कृप कपर्दा सुशुक्लांशुका कल्पदेहा सरस्वती शुक्लां शुका कल्पदेहा सरस्व अपि त्वन्मयैवेषि वाचामधीशा। अपि तन्मयैवेतुवाचा मदीसा। ये उपरि तत्र प्राधानिके रहस्ये वर्तते एवं युवतया सत्यः पुरुषत्वं प्रपेदिरे आगच्छति न वा। तो आदौ देव भगवती स्वयं स्वात्मानं त्रेधा विभजति सा त्रिदेव्यः पुरुषत्वं प्रपेदिरे ब्रह्मा विष्णु रुद्र इति आकारेण परिणता पुनः ता एकैकस्य द्वि भागः अभूत् और तेषु भागद्वयोः अन्योन्य संबंधेन त्रिगुणात्मिका सृष्टि अर्थात जगज्जन्मादि हेतुत्वम् आपाततः भगवत्या एव वर्तते एतेषां पृथक् नास्ति। अत्र तु शङ्कराचार्यवर्येण किं लिखितं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वामी वपुरीशस्तिरयति सदा पूर्वः सर्वं तदेमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः। भगवत्याः भ्रूलतिकयाः क्षणचलितेन एकक्षण किञ्चित् भ्रूलतिका भ्रूभङ्गमात्रम् अनुसृत्य ब्रह्मा सृजति विष्णुर्पालयति रुद्रः संहरति और सदाशिवः ईश्वरः एतान् तिरस्कृत्वा स्वयमपि स्वात्मानं तिरस्करोति और नादात्मना सदाशिवात्मना परिणमति और तत् कथं भवति केवलं भगवत्या भ्रूलतिकायाः ईषत् तत्रैव न लिखितं तत्र प्रेरकत्वम् एतेषामपि आज्ञापकत्वम् किन्तु अत्र स्वयं भगवती एव एतान् रूपान् विभरति और कृत्येषु तत्तत् सम्बन्धि कृत्येषु प्रवृत्ता भवति इत्येव लिखितं सचिन्ताक्षमाला सुधा कुम्भ वाचामधीशा सरस्वती रूपेण अक्षमाला चिंतामणि इति हस्ते धारयति सुधा कुम्भ अमृतकलशं धारयति लेखा लेखनी और लेखाधरा यद्वा पुस्तकं धारयति लेखा क्वचित् पुस्तकपर्यायत्वेन अपि स्वीक्रियते तीक्ष्णा नेत्रत्रयी अर्धेन्दुराजतकपर्दा जटाजूटवती और जटायाम् अर्धचन्द्रमा वर्तते सुशुक्लांशुका कल्पदेहा श्वेतवस्त्रधारिणी अंशुका तादृशी सरस्वती अपि त्वन्मयैव ईशी वाचामधीशा या सरस्वती सा भी हे ईश्वरी त्वन्मयी एव। तत्र मयट इति प्रत्ययः विकारे अर्थे नास्ति प्राचुर्ये अर्थे वर्तते। सरस्वती तव विकारः नास्ति मयट प्राचुर्ये अर्थे अर्थात तव वागात्मिकायाः वाक्शक्तिम् आदाय एव वाग्देवतायाः उत्पत्तिर्भवति इत्यत्र निगूढोऽभिप्रायः वर्तते। न शतशङ्खचक्राचलत खड्गभीमा शङ्खचक्राचलत् खड्गभीमा ज्वलत् नदत सिंहवाः ज्वलत् तुङ्गमौली नरतुङ्गवाः ज्वलत्तुङ्गमौली द्रवद्दैत्यवर्गा स्तुवत् सिद्धसङ्घा द्रवदैत्यवर्गा स्तुवत्सिन्धसङ्गा त्वमेवैषि दुर्गापि सर्गादिहीने। त्वमेवेति दुर्गापि सर्गादिहीन। हे सर्गादिहीने अर्थात नित्ये यस्य सर्गः नास्ति सृष्टिः नास्ति तस्य स्थितिर्नास्ति तस्य अन्तः नास्ति अर्थात सदातनत्वात् सर्गादि आदि इति पदेन स्थितिः लय इत्येषां निषेधः कृतम्। तो हे सर्गादिहीने हीने यत्र सम्बुद्ध्यन्तं वर्तते त्वमेव हे ईशी त्वमेव दुर्गापि
कीदृशी दुर्गा लशतशङ्खचक्रा चलत्खड्गभीमा शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां स्मर्यते ध्यानश्लोकं किं वर्तते त्रिभुवनमखिलं तेजसा पूरयन्तु दिवा में द्रवदैत्यवर्गास्तवत् सिद्धसङ्घाः त्वमेवेशि दुर्गापि सर्गादिः हे सर्गादि अर्थात सर्गादि या सर्गादि हेतुः तस्य सर्गादि हीनत्वं सर्गादिमत्वं तस्य संगतं सुसंगतं नास्ति पुरारादिदेहार्धभागा भवानी गिरीन्द्रात्मजत्वेन गिरीन्द्रात्मजात्वेन येषा विभाति गिरीन्द्रात्मजातेन येषा विभाति महायोगी वन्द्या महेशा सुनाथा महायोगी वन्द्या महेशा सुनाथा महेश्यम्बिका ततः त्वन्मयैव ततस्त्वन्मयैव महेशम्बिका तत्तन्मयैव ततस्त्वन्मयैव महेशम्बिका तत्तन्मयैव। हे भवानी पुरारादेः शिवस्य अर्धदेहभागाः तस्य अर्धनारीश्वर इत्यादि ध्यानेन अर्धाम्बिकेशमनिशं वपुराश्रयामि गिरीन्द्रात्मजात्वेन गिरीशस्य हिमालयस्य दुहितारूपेण या विभाति महायोगिभिर्या वन्द्यते तद् योगिभिः ज्ञानेच्छा क्रिया इत्यादि रूपेण या सदैव उपास्यते सा महेशा सुनाथा सा महेशा सुनाथा हे महेश्यम्बिका महेश्वरस्य स्त्री प्रत्यय महेशी हे अंबिके तत्वतः तन्मया एव तो दुर्गा ये या शिवस्य अर्धांगम अलंकुर्वती भगवती वर्तते सापि वस्तुतः तवैव रूप तत्र वर्तते अन्यत्र गिरामाहुरदेवीं द्रोहिणगृहिणीवागमविदो हरे पत्नी पदमां हरसहचरी मद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सी महिमा महामाया विश्वं भ्रमयसि परब्रह्ममयिषी महामाया विश्वं भ्रमयसि त्रिदेवान् अपि भ्रमयसि यः अपि वर्तते अस्मिन् रामचरित्रमानसे रामचन्द्र महाभागाः सन्ति किम् एवमाचार्य तत्र त्रिदेवानामपि भ्रामकत्वं प्रेरकत्वं प्रोक्तम् विधिहरिशम्भु न चावनिहारे एवम् एवम् जग पेखन क्या जग देखनि हारे विजय हरि सम्मुन चा ते भी न जानहि मरम तुम्हारा और तुम को वर नहीं पारा त्रिदेवानाम अपि अविषयत्वात् येषामपि प्रेरकत्वात् भगवती तुरीया कापि त्वं दुरधिगमनस्य महिमा तर्हि एव सा एव तुरीया भगवती वाग्देवता रूपेण दुर्गाम्बिका रूपेण और भवानी रूपेण विभर्ति रूपान् विभर्ति रूपेण विराजते लसत्कौस्तुभोद्भासिते व्योमनीले लसत्कौस्तुभोद्भासिते व्योमनीले वसन्तीं च वक्षस्थले कैटभारेः वसन्तीं च वक्षस्थले कैटभारे जगदवल्लभां सर्वलोकैकनाथां जगद्वल्लभां सर्वलोकैकनाथां यान्तां महादेव्यहं त्वामवैमि श्रियन्तां महादेव्यहं त्वामवैमि। हे महादेवी अहं त्वां कथं जानामि त्रिपुरा भगवत्या अवान्तर रूपाणि अनुद्य वागात्मकं रूपं दुर्गात्मिका रूपम और अर्धनारीश्वर रूपम अनुद्य अहम भगवत्या वास्तविकं स्वरूपं कथं जानामि यत् व्योमवत् नीलाकारे भगवतः नारायणस्य वक्षस्थले कौस्तुभे यः सर्वलोकैकनाथे सर्वलोकानां नाथे कैटभारे जगद्वल्लभां कौस्तुभे
कौस्तुभे वक्षस्थलस्थिते कौस्तुभे या श्रीरूपेण निवसति अहं त्वामेव अवैमि। चंड्यामपि वर्तते। मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागर नौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा। अग्रे किं वर्तते? ओ त्वमेव मौली गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा श्रीकैटभारिहृदयैककृताधिवासा। श्रीकैटभारेः हृदये या श्रीवत्सलाञ्छनरूपेण या निवसति सा अहं त्वां हे महादेवी अहं भवत्याः तां रूपम् अवैमि जानामि उपासयामि यद्वा। अजात्री गुहाब्जक्षपौत्रीन्दगानाम् अजाद्रीद्गुहाब्जाक्षपोत्रेन्दकानां महाभैरवस्यापि चिह्नं वहन्त्यो महाभैरवस्यापि चिह्नं वहन्त्यः मातरा विभो मातरः सप्त तद्रूपरूपा सुरत्यं त्वद्दंश महादेवी ताश्च। महादेविताश्च। तो अजा ये महाभैरवस्यापि चिह्नं दधत्यः अर्थात महाभैरवः मातरः सप्तमातरः ब्राह्म्यादि सप्तमातरः एतेषां रूपेण विभो अजाद्रीट गुहा अब्ज अक्ष पोत्रीन्द्रगाणम्। अजः ब्रह्मा अद्रीट महेश्वरः गुहः स्कंदः अब्जाक्षः विष्णुः कमलनयनः पौत्रीन्द्रः वराह पौत्री इति वराह इन्द्रः पौत्री वराह इन्द्रः महाभैरवः एते येषां चिह्नेन चिह्नेभ्यः शोभितः। अर्थात ये ब्राह्मी महेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री चामुंडा ये सप्त शब्द मातृका शक्ति रूपेण भगवती स्फुरन्त्यस्पदंशाः एतावता भगवती एव एतासां मुख्य देवीनां रूपेण स्वात्मानं बिभर्ति इति उक्तम्। इदानीम् अंशरूपेण सप्तमातृका रूपेण देवी एव वर्तते इति 63तमे श्लोके प्रतिपादितम्। अजस्य बहुति ब्रह्मणः ब्रह्माणि अजः तो अत्र महाभैरवस्यापि चिह्नं वहन्त्यः। महाभैरवस्य चिह्नं महाभैरवः एव अष्टधा यथा सप्तरूपा भगवती विभक्ता तथैव महाभैरवः अपि असिताङ्गरुरु चण्डक्रोध उन्मत्त कपाली भीषण संहार इत्यादि अष्टरूपं सप्तरूपं वा धृत्वा एतेषां सहैव विहरति। विभो मातरः सप्त तद्रूपाः सप्त तद्रूपरूपा स्फुरन्त्यः तदंशा महादेवी चाश्च। समुद्यद्दिवाकृत्सहस्रावभासा समुद्रद्दिवाकृत्सहस्रावभासा तदा सन्तता शेषविश्वावकाशे सदा सन्तताशेषविश्वावकाशे लसन्मौलिबद्धेन्दुलेखे सपाशा लसन्मौलिबद्धेन्दुलेखे सपाशा अंकुशाभीद्यभीष्टात्तहस्ते नमस्ते। अंकुशाभित्यभिष्टात्तहस्ते नमस्ते। इदानीं भोगैश्वर्याः स्थूलं ध्येयं रूपं प्रतिपाद्यते। बालरविद्युति बिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदां कुशपाशा भीजिकरां प्रभजे भुवनेशी। दिवाकर सहस्राभभासा एक सहस्र उद्यद्दिवाकराणां उद्यद्दिवाकरा रक्तवर्णम् अरुणवर्णं भवति। तादृशं
भासा तादृशी आभा यस्य सदा संतताशेष विश्वावकाशे संतत अशेष विश्वावकाशे अर्थात विश्वावकाशे विश्वस्य विरामे संतता सदा संतता विश्वस्य विरामे प्रलयेपि या सदैव वर्तमान अर्थात नित्या लसन मौदि बंधेन्दुरे बद्धेन्दुलेखे यस्य मूर्धने स्थाने अर्धचंद्रा वर्तते क्वचित अर्धचंद्र वर्तते क्वचित इंदुलेखा लेखा एक रेखा एव यत् रेखा मात्रं भवति इंदुलेखा क्वचित अर्धेन्दु सपाशांकुशाभीति अष्टाभीष्ट आत्तहस्ते नमस्ते एकेन पाशः अपरेण अंकुशः अन्येन वरदमुद्रा तृतीयेन अभीतिमुद्रा यया धार्यते तादृशीं भगवत्यै ते नमस्ते नमः प्रभा कीर्तिकांति दिवारात्रिसंध्या प्रभा कीर्तिकांति दिवारात्रि संध्या क्रियाशातमिश्रा क्षुधा बुद्धिमेधा क्रियासा तमित्राकृता बुद्धिमेरा धृतिर्वाङ्मते सन्नते श्रेष्ठ शक्तिः धृतिर्वाङ्मते सन्नते कृष्णभक्ति त्वमेवेशीयन्ये च शक्ति प्रभेदा। त्वमेवेति अन्ये च शक्तिप्रभेदा। अत्र ये अन्ये च शक्ति प्रभेदा शक्ति है ये केचन अन्य प्रभेदा सन्ति अस्मिन् श्लोके सर्वे न समाविष्टा अन्ये को लभ्यन्ते सप्तशत्याः पंचमे अध्याये वर्तते नमो देवी महादेवी शिवाय सत्यं नमः नमः प्रकृतिदेवताय भद्राय नियतापणतास्ताम्। अस्मिन् ये नो या देवी सर्वभूतेषु प्रभारूपेण संस्थिता कीर्तिरूपेण संस्थिता कान्तिरूपेण संस्थिता दिवारूपेण संस्थिता रात्रिरूपेण संस्थिता क्रियारूपेण संस्थिता एताः एकविंशति अधिकाः देव्याः प्रभेदाः सन्ति अवान्तरभेदाः सन्ति एतान् यत्र केचन एव उल्लिखिताः तो ते सर्वेपि त्वमेव अर्थात् भवती एव एतान् रूपान् धृत्वा तत्तत् किं भवत्या तत्र किं प्रोक्तं यदा यदा बाधा दानवोत्था भविष्यति तदा तदा अवतीर्याहं करिष्ये हरिसंशयम् इत्यादि रूपेण यादृशी बाधा भवति तादृशं रूपं भगवत्या धार्यते। अत्र एकविंशति शक्तिप्रभेदरूपेण एकविंशत्यधिकरूपेण भगवती धारयति पंचमेऽध्याये अस्य विस्तरः वर्तते। अत एव ये अन्ये च शक्तिप्रभेदा इति अत्र विशेषतया लिखितम्। हरे बिन्दुनादे सशक्त्याच्च शान्तये हरे बिन्दुनादै सुभक्त्याख्यकान्तये नमस्तेस्तु भेदप्रभिन्ने रविन्ने नमस्ते तुभेदे प्रभुन्ने रविन्ने तदा सप्तपाताललोकाचलाब्धि तदा सप्तपाताललोकाचलाब्धि बृहद्दीपधातु स्वरादिस्वरूपे बृहद्दीपधातुस्वरादिस्वरूपे हरे बिन्दुनादे हदार रकार बिन्दुनाद शक्ति शांति इत्यादि रूपेण भेद प्रभिन्ने भेद इत्यादि भेद रूपेण या भिन्ना तत्र अभेदेपि भिन्नवत् प्रतिभाति तादृश्यै भगवत्यै नमस्ते। अभिन्ने सदा सप्तपाताललोकाचलाब्धि ये सूक्ष्म रूपेण हे इति हर वधू इत्यपि हरे हे हरस्य ये हरे हरपत्नी इत्यपि अस्य हरे इति अर्थः। तो हरे हकार रेफयोः अनन्तरं यद् बिन्दुनादः शक्तिः इत्यादीनां भवति हकार रकार ईंकार नादः बिन्दुः रोदिनी नादनादान्त शक्ति व्यापिनी उन्मनी समनी उन्मनी इत्यादि रूपेण या स्वयं अभिन्नापि एतेषां रूपेण भिन्नतया प्रतिभाति सा तादृश्यै नमस्ते। अद्वितीय स्थूल रूपेण या सप्तपाताल लोकाचल सप्तपाताल तल तल वितल तलातल कानि सप्तपाताल पातालानि तल अतल तलातल तलातल महातल पाताल पाताल सप्तपाताल लोकेन और लोकाचलाब्धि लोकाचला भूरादि सप्तलोकाः अचलाः सप्त मेरु सुमेरु हेमाद्रिः इत्यादि सप्त अचल
अप्ति ये अप्ति सप्त रूपेण सप्त समुद्र रूपेण ग्रह सूर्यादि ग्रह रूपेण सप्तद्वीप कौंच प्लक्ष शाल्मली जम्बू इत्यादि सप्तद्वीप रूपेण धातु रूपेण धातुः त्वगसृक मेद तदसृक मांस मेद अस्ति मज्जा शुक्ल धातु रूपेण और स्वरादि रूपेण षड किं भवति षडज दैवत गांधार मंद्र ये सरगम रूपेण सकार सप्त स्वरादि रूपेण भवति एव स्थूल रूपेण एवं विराजते और हृल्लेखा रूपेण हकारम् आरभ्य और तस्य उन्मनी पर्यन्तं भगवती विराजमाना। किन्तु अत्र हरे इत्यस्य अर्थः केनचित् हिन्द्यां हे हरपत्नी केवलचितम्। तो अत्र अग्रे हरे और बिन्दुनादिस्य लिखितम्। तो अर्थात् उभयथापि अस्य किं भवति ये डमरुमणि न्यायेन डमरुमणि जानाते किमुजी बॉबी भट्टजी ये डमरु भवति एक मणि भवति मणि कंकण सदृशं तेनैव डमरु इत्यस्य उभयोः पार्श्वे ताडनं भवति। डमरु इत्यस्य तदानीम् एकं पार्श्वं ताडयति और एवं चालिते सति द्वितीयम् अपि पार्श्वं ताडयति। तो अनेन हरे इत्यस्य सम्बुद्ध्यन्तमपि रूपं सिद्ध्यति और हे हरे अपरः हकार रकारे सप्तम्यन्तम् आधारेपि हरे। नमस्ते समस्ते समस्तस्वरूपे नमस्ते समस्ते समस्तस्वरूपे समस्तेषु वस्तुषु अनुस्यूतशक्ते समस्तेषु वस्तुष्वनुस्यूतशक्ते स्थूलसूक्ष्मस्वरूपे महेशी स्थूलसूक्ष्मस्वरूपे महेशि हृदे बोधरूपे प्रबोधस्वरूपे मृते बोधरूपे प्रबोधस्वरूपे एवं भगवत्याः समस्त स्वरूपे व्यस्ति स्वरूपे समस्ते समस्त रूपं विश्वाकारे विश्वे यत्किमपि विद्यमानं तत्स्वरूपं धृत्वा नव समस्त स्वरूपम् और विश्वरूपे समस्त स्वरूप समस्त रूपे और समस्त स्वरूपे समस्ताकृति ही समस्त स्वरूपे समस्तेषु वस्तुषु अनुस्यूत सकते अर्थात प्रपंचात्मिका प्रपंच स्वरूपिणी प्रपंचे अनुस्यूतम प्रपंचे प्रपंचातीतम प्रपंच रूपे प्रपंचे अनुस्यूतम अनुस्यूता सिद्धस्थूल सूक्ष्म स्वरूपे हे महेशी स्थूल स्वरूपेण या भवति समस्त समस्त रूपिणी क्यों अतोहम विश्वरूपां तां नमामि परमेश्वरी सर्वं देवीमयं जगत् सर्वदेवमयी सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोहम विश्वरूपां तां त्वां नमामि परमेश्वरी। तो अस्य अर्थः भवति समस्ते हे समस्ते ते नमः। समस्त स्वरूपे समष्टि रूपे यत्किमपि भुवि यत्किमपि विद्यते तद्रूपे समस्तेषु वस्तुषु अनुस्यूत शक्ति समस्त रूपे समस्त स्वरूपे हे समस्त स्वरूपे हे समस्त वस्तुषु अनुस्यूता प्रपंचावच्छिन्नत्वेन या अनुस्यूता अनुगता श्रितस्थूल रूपेण समस्तः सूक्ष्म रूपेण समस्त स्वरूपः और सूक्ष्म रूपेण प्रपंचावच्छिन्नत्वेन प्रपंचे वस्तुषु अनुस्यूता एतादृशी महेशी स्मृते बोधरूपे प्रबोधस्वरूपे हे स्मृति रूपिणी महेशी बोधरूपे अबोधरूपे अहम विद्या अविद्या च अहम ये किं वर्तते अस्मिन् स्तोत्रे देव्यधर्वशी विद्यां च अहम विद्या विद्ये वेदि सत्ये विद्यात्मिका भी भगवती अविद्यात्मिका भगवती बोधरूपिणी भी भगवती अबोधरूपिणी भगवती
मत्तस्मृतिर्ज्ञानम् अपोहतम् मनोवृत्तिरस्तु स्मृतिस्ते समस्ता मनोवृत्तिरस्तु स्मृतिस्ते समस्ता तदा वा प्रवृत्तिस्तुति स्यान्महेशी तथा वा प्रवृत्तिस्तुति महेशी शरीर प्रवृत्ति प्रणाम क्रिया स्यात् शरीर प्रवृत्ति प्रणाम क्रिया स्यात् प्रसीद क्षमस्व प्रभो संततम में। तीरथ समस्त प्रभो संततम में। तो ये यत् किमपि यदि भवता समस्थूल सूक्ष्म और अति सूक्ष्म स्थूल सूक्ष्म रूपेण भगवती यत् संपूर्णं जगतीं व्याप्नोति स्थूलं सूक्ष्मं च प्रपञ्चं व्याप्नोति तो तद् भगवत्याः स्तुत्यैः स्तुत्यर्थं किमपि अन्यथा नावशिष्यते। काते स्तुतिस्तभ्य परा परा अपरा का उक्तिः काते स्तुतिस्तभ्य परा अपरा का उक्तिः न काफी इत्यर्थः। तो स्मृतिस्ते तव स्मृतिः मनोवृत्ति यन्मनोवृत्ति तव स्मृतिरेव स्यात् तथा वाक्प्रवृत्तिस्तुतिः स्यात् वचोभिर्यत् किमपि मया उच्यते तत्सर्वं तव स्तुतिरेव स्यात्। शरीर प्रवृत्ति प्रणाम क्रिया स्यात् यत् शरीरेण यत् किमपि गमनादिकं क्रियते यद्वा शरीरस्य यद् प्रणिधानादिकं यद् भवति शरीरस्य तो शरीरेण यत् किमपि क्रियते तत्सर्वं भवत्या प्रणामैव स्यात्। प्रसीद क्षमस्व प्रभो संततम में। तो एवं हे प्रभो मम क्षमस्व क्षमस्व अत्र दार्ढ्यं यतो ये पृथक्तया गुलिका वर्तते न भगवत्याः नामस्मरणं वरं न भूयात् यत् किमपि वचोभिः मया उच्चार्यते जपो जल्पः शिल्पं सकलमपि मुद्रा विरचनं गतिप्रादक्षिण्यं क्रवणमशनात्यापतिविधि प्रणामसंवेश सुगमखिलमात्मार्पणदृशा सपर्या पर्यायस्तव भवतु यन्मे यन्मया यत्किमपि मया विलसितं तत्सर्वं तव सपर्या पर्याय एव भूयेत। प्रसीद क्षमस्व प्रभो संततम ये संततम इत्यनेन सदैव मम मनोवृत्तिः स्मृतिः स्यात् वाक्प्रवृत्तिः स्तवनं स्यात् शरीर प्रवृत्ति प्राणादिक्रिया स्यात् तत्सर्वं एवं मे भूय यत् किमपि मया क्रियते स्मर्यते वचोभिः उच्चार्यते तत्सर्वं भगवत्याः पूजनमेव तावत् स्यात्। श्रवणं गोपी लेखा जप विधिमर्चना विशेषान् लेखा जप विधिमर्चना विशेषान् एतांस्तां स्तुतिमपि नित्यमादरेण एतास्तां स्तुतिमपि नित्यमादरेण योऽभ्यसेत् स खलु परां श्रियं च गत्वा योऽभ्यसेत् खलु परां प्रियं च गत्वा शुद्धं तत्सृजति पदं परस्य धाम्नः। शुद्धं तद्पदं परस्य धाम्नः। तो ये पारमार्थिकं भगवत्या पारमार्थिकं स्तवनं वचनं प्रणाम इत्यादिकं उक्त्वा स्यात् स्यात् इत्यनेन ये विधिलिङ्गं वर्तते प्रार्थना विधि किं वर्तते आशिषि आशिः आशीर्लिङ्गं मम एवं स्यात्। ऋल्लेखा जपविधि विधिम् अर्चना विशेषान् एतास्तां स्तुतिमपि नित्यमादरेण उपरि मनोवृत्ति स्मृतिर्मे वाक्प्रवृत्ति स्तुति इति कृत्वा अर्चनादिकं जपहृल्लेखा जपं न कुर्यादिति तस्य निषेधः अत्र न क्रियते। तच्च स्यात् आदरेण स्तुतिमपि स्यात्। उक्तम् अन्यत्रागमेषु बाह्यार्चाविहीनानां दुर्लभा कौलिकी स्थितिः। यः बाह्यार्चां न करोति तस्य अभ्यन्तरे शरीरे चक्रादौ तस्य स्थितिः न संभवति। तो हृल्लेखा जपः दिव्यां बीजमन्त्रस्य जपः अर्चना विधानं विधिः और एतान् स्तुतिः अपि यः नित्यमादरेण अभ्यसेत स खलु परां श्रियं गत्वा। अत्र श्रियः भवति बहुविधः। एकस्तु द्रविणं भवति यथा वणिक् इत्यादीनां द्रव्यं भवति योगिनां योगलक्ष्मी भवति ब्राह्मणानां ब्रह्मश्री भवति और योगिनां योगलक्ष्मी भवति मोक्षाणां मुमुक्षूणां मुक्तानां मोक्षलक्ष्मी भवति। तो परालक्ष्मी पराश्री परां श्रियं नाम मोक्षलक्ष्मीम् अवाप्य शुद्धं तद्व्रजति पदं परस्य धाम्नः शुद्धः भूत्वा
हृल्लेखा जपादिभिः सः परमं पदं प्राप्नोति। इति हृल्लेखा हृल्लेखा विहितो विधिरुक्तः संग्रहेण सकलोऽयम्। हृल्लेखायाः या विधिः हृल्लेखा जप इत्यादीनां यद्वादशदक्षराः मन्त्रादिनिर्माणं मन्त्रपूजनं वेदीपूजनम् अभिषेकादि या विधिः यत्र उक्तम् अर्गलाप्रभृतियन्त्राणां तत्संग्रहेण अत्र सकलम् उक्तं। योऽस्मिन् नियतमना मन्त्री योगी स्यात् स भोगी च अर्थात श्री सुंदरी सेवन तत्पराणां भुक्तिश्च मुक्तिश्च करस्थ एव। हृल्लेखायाः या विधि उक्ता अस्मिन् यः नियतमनाः मंत्री यः योगी योग तत्र कई बहुप्रकारः जपः भवति। योगी जपः भवति सर्वोत्तमः अनन्तकोटिगुणितः। तत्र मन्त्रस्य एव योगेन प्राणायामादिविधौ यत् तस्मिन् वयम् अधियानाः आसम् अस्मिन् मृगेन्द्रतन्त्रे आसीत् यद् योगिनः किं धारणा ध्यान समाधि तदनन्तरं भवति ऊह तदनन्तरं जपः तादृशः भवति योगी जपः। तो योगी समन्त्री नियतमना यदि भवति मंत्री योगी स्यात् स एव भोगी च। अन्येषां क्वचित् भोगः भवति भोगे सामर्थ्यं न भवति क्वचित् भोग एव न भवति भोगे केवलम् अभिलाषः भवति। तो एवं यथा स्वर्गादिसुखं भवति यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरं तादृशं सुखं हृल्लेखात्मिकाया तत्र सैश्वर्य हिरण्यगर्भ भूतायाः भगवत्याः भुवनेश्वरी अंबिकायाः जप आराधनादिभिः स तु योगी अपि भवति मंत्री अपि भवति भोगान् च पुष्कलं प्राप्नोति इति एतावता मीमांसितम्। द्वादशमे पटले रमाबीजस्य विधानं वक्ष्यति तत् श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभासे। अच्छा जी नारायण। आचार्य तो नमो नारायण। प्रणम्यन्ते स्वामी चरण। नारायण। प्रणम्यन्ते स्वामी चरण।